तस्वा मारुताः पृथ्वीमातरः सुवञ्जावानो विधते गुजगमयाः अग्निजीव्या मानवाः सूरचक्षसो विश्वेनो देवा अवसागमन्यः भद्रं कर्णेभिः शृणुयाम देवा भद्रं पर्षेमा च भृजजतराः अङ्गै तुष्टो वागुंसस्तनु ब्रेवसे महि देवहितञ्जदायुः सतमेन्नो सरिदो अन्ते देवा जतरा निश्चकर जरसन्तनु नाम पुत्रा सोऽत्र पितरो भवन्ति मध्यारीरिकतायुर्गन्त्यो आदित्योरादितिरन्तर्चं माता स पिता स पुत्रा विश्वे देवा आदिते पञ्चजना आदितृजातमादितृजातमं द्यो शान्तिरन्तर्जगुं शान्तिः पृथिवी शान्तिरापः शान्तिरोगधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्ति ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेव यतो यतः समीहते ततो लोकभयं कुरु सन्नः कुरु प्रजाभ्यो वयं नः पशुभ्यः सुशान्तिर्भवतु। भारत माता की जय। भारत माता की जय। भारत माता की जय। गुरुवार सरकार की जय। गुरुदेव भगवान की